श्री परमात्मने नमः। अथ ध्यानम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं स्माङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथनम्। ॐ विश्वं विष्णु वषट्कारो भूतभव्य भवत्प्रभुः भूतकृत् भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्यय पुरुषः साक्षी क्षेत्रज्ञो क्षर एव च। योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपु श्रीमान् केशव पुरुषोत्तमः सर्वसर्वशिवस्थाणुर्भूतार्तिनिधिरव्यय सम्भवो भावनो भर्ता प्रभव प्रभुरीश्वरः स्वयम्भु शम्भुरादित्य पुष्कराक्षो महासुनः अनाधिनिधनो दाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो मर प्रभुः विश्वकर्मा मनुस्त्वष्टा तभिष्टथभिरो ध्रुव अग्राहा शाश्वत कृष्णौ लोहिताक्ष्य प्रतर्दनः प्रभुतस्ते ककुब्धाम पवित्रं मङ्गलं परम् ईशान प्राणद प्राणो ज्येष्ठश्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुरादर्श कृतज्ञ कृतिरात्मवान् सुरेश शरणं शर्म ईश्वरेता प्रजाभवः अह संवत्सरो व्यालः प्रत्यय सर्वदर्शनः अज सर्वेश्वर सिद्ध सिद्धि सर्वादिरच्युतः वृषकपिरमेयात्मा सर्वयोगविनिश्रितः वसुर्वसुमना सत्य समात्मा समित समः अमोघ पुण्डरीकाक्षो विषकर्मा वृषाकृतिः रुद्रो बहुशिरा ब्रभ्रो विश्वयोनि शुचिस्रवः अमृत शाश्वतस्थाणुर्वरारहो महातपः सर्वज्ञ सर्वविद्भानो विश्वक्सेनो जनार्दनः वेदो वेदविदग्व्यङ्गो वेदाङ्गो वेदविद कविः लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्व्यूह चतुर्द्रंष्ट चतुर्भुजः ग्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनोघ विजयो जेता विश्वयोनि पुनर्वसुः उपेन्द्रो वामन प्रांशुरमोघ शुचिरुर्जितः अतीन्द्र सङ्ग्रह सग्रो जितात्मा नियमो यमः वेदो वैद्य सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्सायो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महादुधिः अनिदेश्य वपु श्रीमान् अमेयात्मा महाधृतिः महेशवासो महीभर्ता श्रीनिवास सतां गतिः अनिरुद्रसुरानन्दो गोविन्दो गोविदां पतिः मरीचिर्धर्मनो हंस सुपर्णो भुजगोत्तमः हिरण्यनाभसुतापा पद्मनाभ प्रजापतिः अमृतु सर्वदिक्सिंह सन्दाता सन्धिमान् स्थिरः अजो दुर्मसन शास्ता विशुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्य पराक्रमः निमिषो निमिषस्रग्भि वाचस्पतिरुदारधिः अग्राणे ग्रामणे श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्रच्छात् सहस्रपात् आवर्तनो निमित्तात्मा संवृत्तः सम्प्रमर्दनः अह संवर्तको बहिन् अनिलो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वदिग्विश्वभृग्विभुः सत्कर्ता सत्कृत साधु जगुर्नारायणो नरः असङ्ख्ययो प्रमेयात्मा विशिष्ट शिष्ट किच्छुचिः सिद्धार्थ सिद्धि सङ्कल्पः सिद्धिद सिद्धि साधनः वृषाहि वृषभो विष्णु वृषपर्वा वृषोदरः वर्धनो वर्धवानश्च विभक्त श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसु नैकरूपो बृहद्रूप शिपिविष्ट प्रकाशनः ओजस्तेजो धुतिधर प्रकाशात्मा प्रतापनः हृदस्पष्टाक्षरो मन्त्र चन्द्रांशुर्भास्कर धुतिः अमृतांशुद्भवो भानु शशबिन्दु सुरेश्वरः औषधं जगतस्येतु सत्यधर्म पराक्रमः भूतभव्य भवन्नाथ पवन पावनो नलः कामः कामकृत्कान्त काम कामप्रद प्रभुः युगाधिकृत युगावर्तो नैकमायो महासनः अदृश्यो व्यक्तरूपश्च सहस्रजितनन्तजित् इष्टो विशिष्टशिष्टेष्ट श्रीखण्डी नौसो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महेशधरः अच्युत प्रथित प्राण प्राणदो वासवानुजः। अपां निधिरनिष्ठान अप्रमत प्रतिष्ठितः। स्कन्द स्कन्दधरो दूर्यो वरदो वायुवाहनः। वासुदेवो बृहद्भानु आदिदेव पुरन्दरः। अशोकस्थारणस्तार शूरशौरिजनेश्वरः। अनुकूलशतावर्त पद्मी पद्मनिवेक्षणः। पद्मनाभो रविन्दाक्ष पद्मगर्भशरीरवित्। महाद्रिरिद्धो विद्यात्मा महाक्ष्यो गरुडध्वजः। अतुल सरभो भीम समयज्ञो हविर्हरिः। सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितञ्जयः। विच्छरो रोहितो मार्गो हेतुर्दामोदरसः। महीधरो महावागो वेगवानमितासनः। उद्भव शोभनदेव श्रीगर्भ परमेश्वरः। करणं कारणं कर्ता विकर्ता गहनो गुह। व्यवसाय व्यवस्थान संस्थान स्थानदो ध्रुव। परिद्रि परमस्पष्ट तुष्टपुष्ट सुवेक्षणः। रामो विरामो विराजो मार्गो नेयो नयो नय। वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः। वैकुण्ठ पुरुष प्राण प्राणद प्रणव पृथु। हिरण्यगर्भ शत्रुघ्नौ व्याप्तो वायुरदोच्छदः। ऋतुसुदर्शन काल परमेष्टि परिग्रह। उग्र संवत्सरो दक्षो विश्रामो विश्वदक्षिणः। विस्तारस्थावरस्थाणो प्रमाणं बीजं व्ययम्। अर्थोऽनर्थो महाकोशो महाभोगो महाधनः। अनिर्भिन्नथ विष्णोर्भुर्धर्मयूप महामहः। न क्षेत्रे नेमि न क्षेत्री क्षमक्षाम समीहनः। यज्ञैज्य महायश्च क्रतुसत्रं सतां गतिः। सर्वदर्शि विमुक्तात्मा सर्वज्ञ ज्ञानमोत्तमः। सुव्रत सुमुख सूक्ष्म सुघोष सुखद सुहित। मनोहर जित क्रोधो वीरबाहुर्विदारणः। स्वापन स्वावसो व्यापी नैकात्मा नैककर्मकृत्। वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः। धर्मगुप्धर्मकृद्धार्मी सदसक्षरमक्षरम्। अभिज्ञाता सहस्रांशुर्विधाता कृतलक्षणः। गवस्तिनेमि सत्त्वस्थ सिंहो भूतमहेश्वरः। आदिदेवो महादेवो देवेशो देवविद्गुरुः। उत्तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातनः। शरीरभूतवृत्भोक्ता कपीन्द्रो गुरदक्षिणः। सोमपो मृतप सोम पुरजित्पुरुषोत्तमः। विनयो जय सत्यसङ्गो दार्शाः सात्वन्तापतिः। जीवो विनियता साक्षी मुकुन्दो मितविक्रमः। अम्भो निधिरनन्तात्मा मयोदधिशयन्तक। अजो महार्य सौभाग्यो जितमित्रप्रमोदनः। आनन्दो नन्दनो नन्द सत्यधर्मा त्रिविक्रम। महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः। त्रिपादर्शी दशादक्ष्यो महाशृङ्ग कृतान्तकित्। वराहो गोविन्द सुषेण कनकान्ति। गुह्यो गवीरो गुप्तश्चक्र गदाधरः। वेदासाङ्गोजित कृष्णो दृढसङ्कर्णो अच्युतः। वरुणो वारुणो वृक्ष पुष्कराक्षो महामनः। भगवान् भगहानन्दी वनमाली हलायुधः। आदित्यो ज्योतिरादित्य सहिष्णुर्गतिसत्तमः। सुधन्वाखण्ड परशु दारुणो द्रविणप्रदः। ध्रुवस्पृक् सर्वदिग्व्यासो वाचस्पतिर्योनिजः। त्रिसामा सामग साम निर्माणं वेशजग्विषक्। सन्न्यास कृशं शान्तो निष्ठा शान्तिपरायणं। सुवाङ्ग शान्तिद स्रष्टा कुमद कुबलेशयः। गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषभृत्। अनिर्वर्ति निमित्तात्मा संक्षेप्ता क्षेमकृच्छिवः। शिवक्ष वक्षा श्रीवास श्रीपति श्रीमताम्बरः। श्रीध श्रीश श्रीनिवास श्रीनिधि श्रीविभावनः। श्रीधर श्रीकर श्रेय श्रीमान् लोकात्रय श्रय। स्वच्छ सतानन्दो नन्दिज्योतिर्गणेश्वरः। विजितात्मा विदेतात्मा सत्कृति छिन्न संशयः। उदृण सर्वतच्च शशु अनिश शाश्वत स्थिरः। भूषयो भूषणो भूतिर्विशोकनाशोकनाशनः। अचिरसमान चर्चित कुम्भो विशुद्धात्मा विशोधनः। अनिरुद्रोपतिरथ प्रद्युम्नो मितविक्रमः। कालिनेमिनिहा वीर शौरीशूरजनेश्वरः। त्रिलोकात्मा त्रिलोकेश केशव केशिहा हरिः। कामदेव कामपाल कामिकान्तकृतागमः। अनिदेश्य वपु विष्णुर्वीरोऽनन्तो धनञ्जयः। ब्रह्मण्यो ब्रह्मकृद् ब्रह्मा ब्रह्म ब्रह्म विवर्धनः। ब्रह्मविद् ब्रह्मणो ब्राह्मी ब्रह्मज्ञो ब्रह्मणप्रियः। महाक्रमो महाकर्मा महातेजा महोरगः। महाक्रतु महायज्वा महायज्ञो महाहवि। स्तव्य स्तव्यप्रिय स्तोत्रं स्तुति स्तोतारणप्रियः। पूर्णपूर्यता पुण्य पुण्यकीर्तिरनामयः। मनोजवस्तीर्थकरो वसुरेता वसुप्रदः। वसुप्रदो वसुदेवो वसुर्वसुमना हविः। सद्गति सत्कृत सत्ता सद्भूति सत्परायणः। शूरसेनो यदुश्रेष्ठ सन्निवास सुयामुनः। भूतवासो वासुदेव सर्वसुनिलयो नलः। द्रपदा द्रपदो दीप्त दुर्धरोथापराजितः। विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान्। अनेकमूर्तिरव्यक्त शतमूर्ति शताननः। एकोनैक सबकटिं यदपदमनुत्तमः। लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः। सुवर्णो वर्णो हेमाङ्गो वाराङ्ग चन्दनान्दगी। विषमशून्यो धृताः शिरश्चलश्चलः। अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृक्। सुमेधा मेधजो धन्य सत्यमेधाधराधरः। तेजो वृषो धुतिधर सर्वशस्त्रविताम्बरः। प्रग्रयो निग्रयो व्यग्रो नैकसिंह गदाग्रज। चतुर्मूर्तिश्चतुर्बाहु चतुर्व्यूह चतुर्गतिः। चतुरात्मा चतुर्भाव चतुर्वेद वेदिकपाद। समवर्तो निवित्तात्मा दुर्जयो दुरतिक्रमः। दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिह। शुभाङ्गो लोकसारङ्ग सुतन्तु तन्तुवर्धनः। इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः। उद्भव सुन्दर सुन्दो रत्ननाभ सुलोचनः। अर्कुबाज सन शृङ्गी जयन्ती सर्वविजयी। सुवर्ण बिन्दुरशोभ्य सर्विभागे सुरेश्वरः। महाहदो महागतो महाभूतो महानिधिः। कुमुद कुन्दर कुन्द पर्जन्य पावनो नीलः। अमृतांशुमृत वपु सर्वज्ञ सर्वतोमुखः। सुलभ सुव्रत सिद्ध शत्रुजी शत्रुतापनः। न्याग्रधो दुम्बरो स्वस्थ चाणूरान्ध्र निषूदनः। सहस्रार्षि सप्तजिव्य सप्तैदा सप्तवाहनः। अमूर्तिरनगो चिन्त्यो भयकृत् भयनाशनः। अणुर्बृहत्कृशस्थूलो गुणभिन्न गुणो महान्। अधृतशोधित स्वस्य प्रवांशो वंशवर्धनः। भारभृत् कथित योगी योगी स सर्वकामदः। आश्रम श्रवण साम सुवर्णो वायुवाहन। धनुर्धनो धनुर्वेदो दण्डोदमीयता दमः। अपराजित सर्वशयो नियन्ता नियमो यमः। सत्त्ववान् सात्विक सत्य सत्यधर्म परायण। अभिप्राय प्रियाहोर्य प्रियकृत् विहाय सद्गतिर्ज्योति सुरुचिर्भूतभुग्विभुः। रवि विरोचन सूर्य सविता रविलोचनः। अनन्तो हुतभुक् सुखदो नैकदो ग्रजः। अनिर्भिन्न तदामर्षि लोकाधिष्ठान मद्भुतः। सनात्य सनतन तम कपिल कपिरवेय। स्वस्तिद स्वस्तिकृत् स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः। अरौद्र कुण्डली चक्री विक्रमयोजितासनः। सप्तातीग सप्तसह शिशिर सर्वरीकरः। अक्रूर पेशलो दक्ष्यो दक्षिण क्षेमिणाम्बरः। विदुत्तमयो वीतभय पुण्यश्रवणकीर्तनः। उत्तरणो दुष्कृतिः पुण्यदो स्वप्ननाशनः। वीरः रक्षणसन्तो जीवनपर्यवस्थितः। अनन्तरूपनन्तश्रीजितमन्युर्भयापः। चतुरसो गभीरात्मा विदिशो व्यादिशो दिशः। अनिर्दिभूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः। जननो जन्म जन्मादि भीमो भीमपराक्रम। आधार निलयो धाता पुष्पहास प्रजागरः। उद्वर्ग सत्पथाचार प्राणद प्रणव पणः। प्रमाणं प्राणनिलय प्राणवित् प्राणजीवनः। तत्त्वं तत्त्वविदेकात्मा जन्म मृत्यु जरादिगः। भूर्भुवस्वरुस्तार सविता प्रपितामह। यज्ञ यज्ञपति यज्ञ यज्ञाङ्गो यज्ञवाहनं। यज्ञभृद् यज्ञकृद् यज्ञी यज्ञभुग् यज्ञसाधनः। यज्ञान्तकृति यज्ञगुह्या मन्नमन्नान्त एव च। आत्मयोनि स्वयं जातो वैखानसामगायनः। देवकीनन्दन स्रष्टा क्षितिज पापनाशनः। शङ्खभिन्नन्दकी चक्री साङ्गधन्वा गदाधर। रथाङ्गपाण्य शोभ्य सर्वप्रारणायुधः। सर्वप्रारणायुध ॐ नम इति।